ॐ श्री गणेशाय नमः। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां मद्विभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमैकं दैवतं लोके किं वाप्येकं परायणं सुवन्तं कङ्कमर्चन्त प्राप्नुयुर्मानवा शुभं। को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्मसंसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं सुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्यं नित्यं भक्त्या पुरुषम् अव्ययं ध्येयं स्वनमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा परमं यो महत्तेज परमं यो महत्तपाः परमं यो महद्ब्रह्म परमं यपरायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययपिता। यथा सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दानुष्टुप तथा देवो भगवान् देवकीसुतः। ॐ विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं तन्नमामि पुरुषोत्तमम्। ओमस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य जपे विनियोगः। मम श्रीकृष्णप्रीत्यर्थं सर्वपापक्षार्थे श्रीपुरुषोत्तमाराधनेन जपे विनियोगः। अथ ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ विश्वस्मै नमः। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृतभूतमृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवपुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभो प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्पष्टः सविष्ठस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतरदनः प्रभूत श्रीककुब्धाम पवित्रमङ्गलं परम ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष
कृतज्ञकृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालप्रत्यय सर्वदर्शनाः अजा सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युताः वृषा कपिरमे आत्मा सर्वयोगविनिःसृताः वसुर्वसुमनः सत्य समात्मा संहिता समाः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिशुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोह महातपाः सर्वग सर्वविद्भानुर्विश्वक्सेनो जनार्दनाः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृताः चतुरात्मा चतुर्व्यूह चतुर्द्रौष्ट्र चतुर्भुजाः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनप्रांशुर्मौघशुचिरोर्जिताः अतीन्द्रसङ्ग्रहा सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः मधवो मधुः अतीन्द्रियो महामयो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् अमेयात्मा महाद्रिदृक् महेश्वासो महीभर्ता श्रीनिवास सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंस सुपर्णो भुजगोत्तमाः हिरण्यनाभसुतपाः पद्मनाभप्रजापतिः अमृत्यो सर्वदृक्सिंह सन्धाता सन्धिमान् शिराः अजो दुर्मर्षणशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्यसत्यपराक्रमः निमिषो निमिषास्त्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्ता सम्प्रमर्दनः असंवर्तको वह्निर् अनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृतसाधुर्जन्युर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छितिः सिद्धार्थसिद्धसङ्कल्प सिद्धिदसिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप क्षिप्रविष्टप्रकाशनः ओजस्तेजोदितिधर प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रं चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भो भानु शशिबिन्दु सुरेश्वरः औषधं जगतस्सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनपावनो नलः कामः कामकृत्कान्त कामकामप्रदप्रभुः युगाधिकृद्युगावर्तो नैकमायो महाशनः अदृशो व्यक्तरूपश्च सहस्रजिदनन्तज्जित इष्टविशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषाः क्रोधाः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितप्राण प्राणदो वासवानुजाः अपां निधिरधिष्ठा नवप्रमतप्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेव बृहद्भानु राधिदेव पुरन्दरः अशोकस्तारिणस्तार शूरशौरिर्जनेश्वरः अनुकूलशतावर्त पद्मीपद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत महर्दिवृद्धो वृद्धात्मा महक्षो गरुडध्वजः अतुलशर्भो भीम समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् मिताशनः उद्भवो क्षोभणो देव श्रीगर्भपरमेश्वरः करणं कारिणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थानसानदो ध्रुवः परर्धिर्परमस्पष्ट स्तुष्टपुष्टशुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषा प्राण
प्राणद प्रणव पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुसुदर्शनकाल परमेष्ठि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणाः विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्यस्थविष्टो धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमक्षामसमीहनः यज्ञैजो महेजश्च क्रतुसत्रं शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुरत सुमुख सूक्ष्म सुखोष सुखद सुरत मनोहरो जितक्रोधो वीरबाहुर्विदारिणः स्वापन स्वशो व्यापी नैकात्मदैककर्म कृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्य नेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरगोप्तिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता अपीन्द्रो भूरि दक्षिणः सोमपो मृतपसोम पुरोजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महारः स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदश्रीदशाध्यक्षो महाशृङ्गकृतान्तकृत महावराहो गोविन्द सुषेणकनकाङ्गदी गुह्यो गभीरो गहनो गुप्तशक्रगदाधरः वेदास्वाङ्गोजितकृष्णो दृढसङ्कर्षणोऽच्युताः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृकः सर्वदृगव्यासो वाचस्पतिरयो निजाः त्रिसामासामगसाम निर्वाणं भेषजं विशक सन्न्यासाकृच्छमशान्तो निष्ठाशान्तिपरायणं शुभाङ्गशान्तिदस्रष्टा कुमदकुवलेशयः गोहितो गोप्तिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षिप्ताक्षेमकृच्छिवाः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमतांवरः श्रीद श्रीस श्रीनिवास श्रीनिधिः श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिचिह्नसंशयः उदीर्ण सर्वतश्चक्षुर् अनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिस्मान्नर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमिनिहावीर शौरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवाकेशी हरिः कामदेव कामपाल कामीकान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मविवर्धनः ब्रह्मवीद् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगाः महाक्रतुर्महायज्वा महायज्ञो महाहविः सव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारिणप्रियः पूर्णपुरैता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः
भूतावासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पतो दृप्तो दुर्धरोऽथा पराजिताः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिशताननः एकोनैकसकं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलाः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो धृतशिलश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक सुमेधा मेधयो धन्य सत्यमेधाधराधरः तेजो वृषोदितिधर सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहु चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंग सुतंतु संतु वर्धनाः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदो रत्ननाभ सुलोचनः अर्को वाजसन शृंगी जयंत सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुबोधकुन्दरकुन्द पर्जन्यपवनो निलाः अमृतांशोऽमृतवपु सर्वज्ञ सर्वतोमुखाः सुलभसुवृतसिद्ध शत्रुजिच्छत्रुतापनः न्यग्रोधो दुम्बुरोऽश्वत्थ षणुरान्ध्रनिषूदनः सहस्रार्ची सप्तजिह्व सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलगुणगुरुञ्जर्गुण्यो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृतकथितो योगी योगीश सर्वकामदाः आश्रमश्रमणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमाः अपराजितः सर्वसः नियन्ता नियमो यमाः सत्त्ववान् सात्विक सत्य सत्यधर्मपरायणः अभिप्रायप्रियार्होरः प्रियकृत्प्रीतिवर्धनः विहाय स गतिर्ज्योति सुरुचिर्हद्भुग्विभुः रविर्विरोचनसूर्य सवितारविलोचनः अनन्तोतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्यः सदा महर्षि लोकाधिष्ठानमद्भुताः सनातनतमकपिलकपिरव्ययाः स्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणाः अरौद्रकुण्डलीचक्रे विक्रम्योर्युतशासनः शब्दातिगशब्दसः शिशिरशर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणाम्बराः विद्वत्तमो वितभय पुण्यश्रवणकीर्तनाः उत्तारणो दुष्कृतयः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणसन्तो जीवनपर्यवसिताः अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशाः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदाः जननो जनजनबाधीर भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः स प्रजागरः ऊर्ध्वगः सत्पथाचार प्राणदप्रणवपणाः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदैकात्मा जन्ममृत्युजरातिगः भूर्भुवस्वस्तरुस्तार्य स पिता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभ्रोद् यज्ञकृद् यज्ञि यज्ञभुग् यज्ञसाधनः यज्ञान्तकृद यज्ञगुह्य मन्नमन्नदैव च आत्मयोनि स्वयं जातो वैखानसा भगायनः देवकीनन्दनसृष्टा हितेशा पापनाशनः शङ्खभृन्नन्दकी चक्रीति शार्धनुवा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणा युधाः ॐ
नमैति नमोऽस्वनन्ताय सहस्रमूर्तये सहस्रपादा शिशिक्षिरोरुरबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। नमः कमलनाभाय नमस्ते जलशायिने नमस्ते केशवानन्द वासुदेव नमोस्तुते। वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोस्तुते। नमो ब्रह्मणे देवाय गोब्राह्मणहिताय च जगदद्विधाय कृष्णाय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कार केशवं प्रतिगच्छति एष निष्कण्टकपन्था यत्र सम्पूज्यते हरिः उपथं तं विजानीयात् गोविन्दरहितागमं। सर्वदेवेषु यत्पुण्यं सर्वतीर्थेषु यत्फलं तत्फलं समवाप्नोति स्तुत्वा देवं जनार्दनं। यो नरः पठ्यते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति दह्यन्तेरिपवस्थस्य सौम्यास्तस्य सर्वे सदा ग्रहाः विलीयन्ते च पापानि स्तवे ह्यस्मिन् प्रकीर्तिते। येन ध्यातः श्रुतो येनायं पठ्यते स्तवाः दत्तानि सर्वदानानि सुरा सर्वे समर्चिताः। इह लोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधिते द्वादशां मम सन्निधौ शनैर्दहति पापानि कल्पकोटिशतानि च अश्वत्थसन्निधौ पार्थ ध्यात्वा मनसि केशवम् पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत। शिवालये पठेन्नित्यं तुलसीवनसंस्थिताः नरो मुक्तिमवाप्नोति चक्रपाणेर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति। विलयं यान्ति पापानि चान्यपापस्य का कथा सर्वपापविनिर्मुक्तौ विष्णुलोकं स गच्छति। श्रीमन्महाभारते शतसहस्रयां संहितायां वैयासिक्यमानुशासनिके पर्वणि दानधर्मेषु भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रं सम्पूर्णम्।